नमः पंगजनाभाये नमः पंगजमालिने नमः पंगजनेत्राये नमस्ते पंगजांग्रये श्री विष्णु पुराण अंशम वंद्र अध्यायम पदिमुंड श्री पराशरव वाच्य द्रवाचिष्टिम च भव्यम च भव्यात शंभुर व्यजायत है शिष्टे राधत्त पञ्चपुत्रान् अकल्मषान् रिपुं रिपुञ्जयं जयं विप्रं वृकलं वृकतेजसं रिभोराधत्तबृहतीं चाक्षुषं सर्वतेजसं अजीजनत्पुष्करिण्यां वारुण्यां चाक्षुषो मणुं प्रजापतेर् आत्मजायां वीरनस्य महात्मनः मनोरजायन्तदश नड्वलायां महौजसः कन्यायाम् तपताम् श्रेष्ठ वैराजस्य प्रजापति कुरूर् तपस्वी सत्यवां सुचिही अग्निष्टोमो दिरात्रस्च शुध्युम्नस्चेति दि देनव अभिमन्युष्च दशमो नद्वलायाम् महव्यसक इदले पुरूर् पुर�

वेणम् एकम् अजायत प्रचार्तम् ऋषयस्तस्य मम करम् वेणस्य पानौ मतिथे सम्बभूव महामुने वेण्यो नाम महीपालो यः पृथुर्परिकीर्तितः येन दुक्ता हितकारणात् श्रीमैत्रेय उवाच परमर्षिभिः यत्र यज्ञे महावीर्य पृथुर्मुनिसत्तम श्रीपराशरवाच सुनीता नाम या कन्या मृत्योप्रतमतोऽभवत् अङ्गस्य भार्या सा धत्ता तस्यां वेनो व्यचायत स मातामहदोषेण तेन मृत्योर्षुदात्मजः निसर्गात्येव मैत्रेय दुष्ट एव व्यजायथ अभिषिक्तो यदा राज्ये सा वेन परमर्षिभिः घोषयामास तथा पृथिभ्याम् पृथिवीपतिः न यष्टव्यम् न भोक्ता यज्ञस्य कस्त्वन्यो ह्यहं यज्ञपतिर्प्रभुः ततस्तम् ऋषयः पूर्वम्पूज्य पृथिवीपतिकलम् वाक्यम् मैत्रेयः समुपस्थिताः ऋषय ऊचुः भो भो राजन् शृणुष्व त्वं यद्वतामस्तवान्खे राज्य देहो पखारय प्रजानां च हितं परम् इदले यत्पदामस तवान्तिके बदल यत्पदाम महीपते அப்படிங்கற பாடபேதம் இருக்கு दीर्घसत्रेण देवेशं सर्वयज्ञेशवरं धरिं पूजयिश्यामभद्रं ते तस्यं शस्ते भविष्यति इदले

सर्वेप्सितावाब्धिम्भृता मत्तकोभ्याधिकोऽन्योऽस्ति कश्चाराध्यो ममापरः कोऽयं हरिति ख्यातो योगो यज्ञेश्वरो मतः ब्रह्माजनार्दनः शम्भुर् इन्द्रो वायुर्यमो वरुणोदात्ता पोषा भूमिर्निशाखरः एते ये च येवास् शाभानुग्रहकारिणः नृपस्यैते शरीरस्तास् सर्वदेवमयो नृपः एवं ज्ञात्वा मया न्यक्तं यद्यथा क्रियतां तथा न ताद्धव्यं न यष्टव्यम् न होतव्यं च बोद्विजा भर्दृशुश्रूषणां धर्मो यता स्त्रीणां परोमतः ममाज्ञापालनं धर्मो भवतां च तथा द्विजाः ऋषय ऊचुः देह्यनुज्ञां महाराज मा धर्मो या दुसंक्षयं हविषां परिणामोऽयम् यदेतत् अखिलं जगत् श्रीपराश्वरौवाच्छ इति विज्ञाप्यमानोऽपि स यदा नोक्तप्रोक्तपुनः पुनः ततस्ते मुनयः सर्वे कोपामर्षसमन्विताः हन्यतां हन्यतां पाप इत्युचुस्ते परस्परम्पुरुषं विष्णुम् अनाधि निधनं प्रभुं यदमाच्छारो न स योग्यो भुवक्पतिः इत्युक्त्वा मन्त्रपूतैस्तैर्कुशैर्मुनिघना नृपं निजग्नुर्निहितं पूर्वम् भगवन्निन्दनाधिना ततश्च मुनयोरेणुम् तद्रशोर् सर्वतो द्विजक हिमेतत इदिचासनात् पप्रच्छुस्ते जनां तथा आख्यातम च जनैस्तेषां छोरी भूते अरराज्यके राष्ट्रे तु लोके इराबधं परस्वाधानं आदुरैहि तेषां उदीर्णवेगानां शोराणां मुनि सत्तम सुमहान् ेनुर्परवित्तापहारिणाम् अतः सम्मन्द्रिते सर्वे मुनयस्तस्य मम तुर् पुत्रार्थम् यत्नतः मध्यमानात्समुत्थस्तौ तस्यो यो पुरुष किल दत्तस्तूना प्रतीकाश कर्बाटश्चातिकृस्वकः किं करोमीति तान् सर्वान् स विप्रान् आहचातुरः निषीचुस्ते निषादस्तेन सोऽशैलनिवासिनः निषाधा मुनिषार्धोल पापकर्मोपलक्षणाः तेन द्वारेण तत्पापम् निष्क्रान्तम् तस्य भूपतेः निषादास्ते ततो जाता वेनकल्मषनाशनाः तस्यैव दक्षिणम् हस्तम् ममन्तुस्ते ततो द्विजाः मथ्यमाने च तत्राभूत् पृतुर्भैन्यप्रथा भवान् दीव्यमानस्वपुषा साक्षात् अग्निरिव ज्वलत् अद्यम् आ जगवम् नाम का त्वपात ततो धनुः सराश्च दिव्या नवसह कवचम च पपातः तस्मिन् जाते तु भूतानि संप्रकृष्टानि सर्वशः सत्पुत्रे नैव जातेन वेनोपि त्रिदिवं ययो पुन्नाम्नो नरकात्रातः सुतेन सुमहात्मना इधर सत्पुत्रे नैव जातेन अधिक बदला

समागम्यत अधा वैन्य हस्ते तु दक्षिणे चक्रं दृष्ट्वा तस्य पितामहः विष्णोरंशं मत्वा विष्णुचक्रं करेच्छिन्नं सर्वेषां चक्रवर्तीनां भवत्यव्याहतो यस्य प्रभावस्त्रिदशैरपि महता राजराज्येन पितुर्वैन्यप्रथापवान् सोऽभिषिक्तो महातेजा विधिवद् धर्मकोविदैः पित्रापराजितास्तस्य प्रजास्तेनानुरञ्जिताः अनुरागात्ततस्तस्य नाम राजेत्यथायथ आपस्तम्बिरे चास्य समुद्रमभियास्यतः पर्वताक्षत तधुर्मार्गम् ध्वजपङ्गश्च न भवत् अकृष्टपश्या पृथ्वी सिध्यन्त यन्नानि चिन्तया सर्वकामदुखाखावस पुटके पुटखे मधु इदले सिध्यन्त यन्नानि कि बदला सिध्यन्त ارتानी அப்படிங்கற பாడவேதம் तस्य वैजातमात्रस्य

पात्रम स्तोत्रस्य चापरम् इति कर्म एतत् अनुरूपं वां तु बदल कर्म एतत् अनुरूपं च अपिङ्ग्र ततस्तौ चतुर्विप्तान् सर्वाने भक्तृताञ्जलि अद्य जातस्य नो कर्म ज्ञायते स्य महीपथेः गुणा न न चास्य प्रतितं यशः स्तोत्रम् किमाश्रयम् त्वस्य ऋषय ऋषयुचुः करिष्यत्येष चक्रवर्ती महाबलभविष्यो ये चास्य तैरयं नृपः श्रीपराशरौवाच ततः स नृपतिस्तोषम् तत् श्रुत्वा परमं ययौ

आदतः चक्रतुश्चोत्रं प्रतोर्वैण्यस्य धीमतः भविष्यैः कर्मभिर्सम्यक् सुश्वरौ सूतमागतौ सत्यवाग्दानशीलो यं सत्यसन्धो नरेश्वरः क्रीमान् मैत्रक्षमाशीलो विक्रांतो दुष्टशासनकः धर्मज्ञस्य कृतज्ञस्य दयावान् प्रियभाषकः मान्यान् मानयिता यज्वा ब्रह्मण्यः साधु सम्मतः समशद्रौ च मित्रे च व्यवहारस्थितौ नृपः सूतेनोक्तान् गुणा नित्यम् स तथा मागधेन च चकार हृदितादृक्ष कर्मणा कृतवानसौ ततस्तु पृथिवीपालस् पालयन् पृथिवीम् इमाम् विदैर्यज्ञैरि दक्षिणैः पृथिवीनाथ उपतस्तु क्षुधार्तिथाः ओषधीषु प्रणष्टासु तस्मिन् काले ह्यराजके तमोचुस्ते नता पृष्टास्तत्रागमनकारणम् प्रजा ऊचुः अराजके दरिद्र्या सकलौषधीः प्रजा सर्वा प्रजेश्वर प्रजा प्रजापालो निरूपितः देहि न क्षुत्परीथानां प्रजानां जीवनौषधीः श्रीपराश्रौवाच ततस्तु नृपतिर्दिव्यम् आदाया जगभं दनुः शरांश्च दिव्यान् कुपितः सोऽन्वधावत् वसुन्धरा ततो न नाशत्वरिता दौर्भूत्वा च वसुन्धरा सा लोकान् ब्रह्मलोकाति सन्ध्रासादगमन्मही यत्र यत्र ययौ देवी सा तथा भूतधारिणी तत्र तत्र तु सा वैन्यम् ततस्तम् प्राहवसुधा पृथुं पृथुपराक्रमम् प्रतु प्रवेपमाना तद् परित्राणः परायणा पृथिवी उवाच स्त्रीवधे त्वं महापापम् किम् नरेन्द्रण पश्यसि येन माम् मां हन्तुमत्यर्थं प्रकरोषी नृपोध्यमम् ऋतुर् उवाच एकस्मिन् यत्र निधनम् प्रापिते दुष्टकारिणी बहूनां भवति क्षेमम् तस्य पुण्यप्रधोवतः पृथिवी उवाच उपकाराय यदि मां त्वम् हनिष्यसि प्रजानाम् ते नृपश्रेष्ठभविष्यति ऋतुर् उवाच त्वाम् हत्वा वसुधे भानैर् मच्चासनपराङ्मुखीम् आत्मयोगबलेनेमा धारयिष्याम्यहं प्रजाः श्रीपराश्रौ वाच प्रणम्य वसुधा तं भूय प्राहपार्थिवं प्रवेपिताङ्गि परमं सद्वसं समुपागथा पृथिवीं उवाच उभायतः समारब्धाः सर्वे सिद्ध्यन्त्युपक्रमाः तस्मात् वदाम्युपायम् ते तम् कुरुष्व यदीच्छसि समस्तायामया जीर्णा नरनाथमहौषधीः यदीच्छसि प्रदास्यामि ताक्षीरपरिणामिनीः तस्मात् प्रजाहितार्थाय मम धर्म वृद्धाम्बर तम् तु वत्सम् कुरुष्व त्वम् क्षरेयम् येन वत्सला इदल तम् तु वत्सम् कुरुष्व त्वम् बदल तम् तु वत्सम् प्रयच्छ त्वम् येन वत्सला अपि पाठभेदम् समाम् च कुरु सर्वत्र येन क्षीरम् समन्ततः वरौषधि बीजभूतम् बीजम् सर्वत्र भावये इदल परवशती बीजबूतं वीरस सर्वद्र भावये कप्रिंगर पाडवेद मिरुद्धु त्री पराशरववाच्ष तत उत्सारयामास शैलान्षद सहस्रशः दनुष्कोट्या तधावईन्यस तेन शैला विवर्थिताह नखी पूर्व विसर्घेवै विषमे पृति पुराभवत् न सस्यानि न गोरक्ष्यम् न कृषिक्पतः वैन्यात्प्रभृतिमैतेय सर्वस्यैतस्य सम्भवः यत्र यत्र भूमेर् त्वस्या द्विजोत्तम तत्र तत्र प्रजाः सर्वास् निवासं तत्र तत्र बदला। तत्र प्रजा प्रजासर्वाकुबदल तत्रि अपि आहारफलमूलानि प्रजानाम्भवत्तथा प्रजानाम कृच्छ्रेण महता सोऽपि प्रनष्टास्वोषधीषु वै सकल्पयित्वा वत्सन्तु मनुं स्वायं भुवं प्रभुं स्वपानौ पृथिवीनातो

दैत्यै रक्षोभिर् अद्रिभिः गन्धर्वैर् उरघैर्यक्षैर् पितृभिस्तरुभिस्तथा अत्तत्पात्रम् उपाधाय तद्दुक्तम् मुने पयः वत्सदोक्तृविशेषाश्च तेषाम् तत्योनयो भवत् सैषा धात्री विधात्री च धारिणी पोषणी तथा सर्वस्य तु तपः पृथ्वी विष्णुपादतलोद्भवा एवम् प्रभावस्य पृथुः पुत्रो धेनस्य वीर्यवान् जज्ञे महीपतिस्पूर्वो राजभूज्जनरञ्जनात् य इदम् जन्मवैन्यस्य पृतो सङ्कीर्तयेन्नरः न तस्य दुष्कृतम् किञ्चित् फलधायी प्रजायते

दुःस्वप्नोपशमं नॄणां शृण्वतां एतदुत्तमम् पृथोर्जन्मप्रभावश्च करोति सततं शुभम् इति श्रीविष्णुपुराणे प्रथम अंशे त्रयोदशोऽध्यायः त्रयो सर्वत्र गोविन्दनामसंकीर्तनं गोविन्दा गोविन्द नमः।